हनुमत्सहस्रनामस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः। अनुष्टुप् छन्दः। श्रीहनुमान् हारुद्रो देवता। ह्रीं श्रीं ह्रौं ह्रां बीजं श्रीं इति शक्तिः। किलिकिल रुरुकारेण इति कीलकम्। लङ्काविध्वंसनेति कवचं मम सर्वोपद्रवशान्त्यर्थे मम सर्वकार्यसिद्ध्यर्थे जपे विनियोगः। प्रतप्तस्वर्णवर्णाभं संरक्तारुणलोचनं सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतम्। गोष्पदीकृतवाराशिं उच्चमस्तकमीश्वरं ज्ञानमुद्रां च बिभ्राणं सर्वालङ्कारभूषितम्। वामहस्तसमाकृष्ट दशास्याननमण्डलं उद्यद्दक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत्। ॐ हनुमान् श्रीपदो वायुपुत्रो रुद्रो नघोजरः अमृतुर्वीरवीरश्च ग्रामवासो जनाश्रयः। धनदो निर्गुणशूरो वीरो निधिपतिर्मुनिः। पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः। शिवः सर्वपरो व्यक्तो व्यक्तो व्यक्तोदराधरः। पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः। अनादिर्भगवान् देवो विश्वहेतुर्जनाश्रयः। आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः। भर्गो रामो रामभक्तः कल्याणप्रकृतिस्थिरः। विश्वम्भरो विश्वमूर्तिर्विश्वाकारश्च विश्वपः। विश्वात्मा विश्वसेव्योधा विश्वो विश्वो हरो रविः। विश्वचेष्टो विश्वगम्यो विश्वज्ञेय कलाधरः। प्लवङ्गमः कपिश्रेष्ठो ज्येष्ठो विद्यावनेचरः। बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सुखो ह्यजः। अञ्जनासूनर्व्यग्रो ग्रामशान्तो धराधरः। भूर्भुवस्वर्महार्लोको जनो लोकस्तपो व्ययः। सत्यमोङ्कारगम्यश्च प्रणवो व्यापको मलः। शिवो धर्मप्रतिष्ठाता रामेष्टः फल्गुणप्रियः। गोष्पदीकृतवाराशिः पूर्णकामो धरापतिः। रक्षोग्रह पुण्डरीकाक्ष शरणागतवत्सला। जानकी प्राणदाता च रक्षः प्राणम् आहारः कः। जानकी प्राणदाता च रक्ष प्राणापहारकः। पूर्णसत्त्वः पीतवासाः दिवाकरसमप्रभः। द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः। रक्षोघ्नो रामदूतश्च शाकिनी जीवहारकः। बुभुकारहतारातिर्गर्वः पर्वतभेदनः। हेतुमान् प्रांशुबीजं च विश्वभर्ता जगद्गुरुः। जगद्दात्रा जगन्नाथो जगदेशो जनेश्वरः। जगत्पिता हरिः श्रीशो गरुडस्मयभञ्जनः। पादध्वजो वायुपुत्रो मितपुच्छो मितप्रभः। ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्ट एव च। रामेष्ट एव च। सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः। कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदा शिवः। सन्मतिः सद्गतिर्भुक्तिमुक्तिदः कीर्तिदायकः। कीर्तिकीर्तिप्रदश्चैव समुद्रः श्रीपदः शिवः। उदधिक्रमणो देवः संसारभयनाशनः। वातिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः। लङ्कारी कालपुरुषो लङ्केशगृहभञ्जनः। भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः। श्रीरामदूतः कृष्णश्च लङ्काप्रसादभञ्जनः। कृष्ण कृष्णस्तुतः शान्तः शान्तिदो विश्वभावनः। विश्वभोक्ता च मारिघ्नो ब्रह्मचारी जितेन्द्रियः। ऊर्ध्वगोलाङ्गुलीमाली लाङ्गूलहतराक्षसः। समीरतनुजो वीरो वीरमारो जयप्रदः। जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः। पुण्यकीर्ति पुण्यगति जगत्पावनपावनः। देवेशोजितरोधश्च रामभक्तिविधायकः। ध्याता ध्येयो नभः साक्षी चेतश्चैतन्यविग्रहः। ज्ञानदः प्राणदः प्राणो जगत्राणसमीरणः। विभीषणप्रियशूर पिप्पलाश्रयसिद्धिदः। सुहृत्सिद्धाश्रयः कालः कालभक्षकभर्जितः। लङ्केशनिधनस्थायी लङ्कादहक ईश्वरः। चन्द्रसूर्याग्निनेत्रश्च कालाग्निप्रलयान्तकः। कपिलः कपिशः पुण्यराशिर्द्वादशराशिगः। सर्वाश्रयो प्रमेयात्मा देवत्यादिनिवाकरः। लक्ष्मणप्राणदाता च सीता जीवनहेतुका। रामध्येयो हृषीकेशो विष्णुभक्तो जटीबली। देवारादिदर्पाः होता कर्ता हर्ता जगत्प्रभुः। नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः। निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः। हनुमांश्च दुराराध्यश्च तत्साध्यो मरेश्वरः। जानकी घनशोकोत्तथापहर्ता परात्परः। वाङ्मयः सदसद्रूप कारणं प्रकृते परः। भाग्यदो निर्मलो नेता उच्चलङ्काविदाहकः। पुच्छबद्धो यातुधानो यातुधानरिपुप्रियः। चायपहारी भूतेषु लोकेशः सद्गतिप्रदः। प्लवङ्गमेश्वर क्रोध क्रोधसंरक्तलोचनः। क्रोधहर्ता तापहर्ता भक्ता भयवरप्रदः। भक्तानुकम्पे विश्वेशः पुरुहूतः पुरन्दरः। अग्निर्विभावसुद्भास्वान् यमो निर्ऋतिरेव च। वरुणो वायुगतिमान् वायुकुबेर ईश्वरः। रविचन्द्रसुखसौम्यो गुरुकाव्यश्चनेश्वरः। राहुकेतुर्मरुद्धोता धाता हर्ता समीरकः। मशकीकृतदेवारि दैत्यारिर्मधुसूदनः। कामः कपि कामपालः कपिलो विश्वजीवनः। भागीरथी पदाम्भोजः सेतुबन्धविशारदः। स्वाहा स्वदा हविकव्यं हव्यकव्यप्रकाशकः। स्वप्रकाशो महावीरो लघुश्चामितविक्रमः। प्रटिनोड्डीनगतिमान् सद्गतिः पुरुषोत्तमः। जगदात्मा जगद्यो निर्जगन्धतो हन्यन्तकः। विपाप्मा निष्कलङ्कश्च महान् महादम्भकृतिः। कं वायुः पृथिवी व्योपो विघ्निर्धिकाल एव च। क्षेत्रज्ञक्षेत्रपालश्च पल्वलीकृतसागरः। हिरण्मयः पुराणाश्च हेचरो भूचरो मनुः। हिरण्मयुः पुराणाश्च केचरो भूचरो मनुः। हिरण्यगर्भसूत्रात्मा राजराजो विशाम्पतिः। वेदान्तवेद्यगोदीश्च वेदवेदाङ्गपारगः। प्रतिग्रामस्थितः सन्ध्या स्फूर्तिदात गुणाकर। प्रतिग्रामस्थितः सद्य स्फूर्तिदाता गुणाकरः। नक्षत्रमाली भूतात्मा सुरविकल्पपादपः चिन्तामणिर्गुणनिधिः प्रजापतिरनुत्तमः। पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् शार्वरीपतिः किलिकिल्यारवत्रस्त भूतप्रेतपिशाचकः। ऋणत्रयहरः सूक्ष्मा स्थूलसर्वगतिः पुमान् अपस्मारहरस्मर्ता श्रुतिर्गाधा स्मृतिर्मनुः। स्वर्गद्वारप्रजाद्वारो मोक्षद्वारा कपीश्वरः नादरूपः परब्रह्मा ब्रह्म ब्रह्म पुरातनः। एको नैको जनः शुक्लस्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसत्तमः। तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कायो बृहद्यशः। बृहदनुर्बृहत्पादो बृहन्मूर्धा बृहत्सनः बृहत्कर्णो बृहन्नासो बृहन्नेत्रो बृहद्गलः। बृहद्यत्नो बृहच्चेष्टो बृहत्पुच्छो बृहत्करः बृहद्यत्नो बृहच्चेष्टो बृहत्पुच्छो बृहत्करः। बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः। बृहच्चिक्तिर्बहद्वाञ्च फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः। देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयः। उत्तराशास्तितश्रीदो दिव्यौषधवस्यकगः शाकामृगकपीन्द्रश्च पुराणः श्रुतिसञ्चरः। चतुरो ब्रह्मणो योगी योगगम्यः परात्परः अनादिनिधनो व्यासो वैकुण्ठपुदिवीपतिः। पराजितो जितारातिः सदानन्दश्च ईशिता गोपालो गोपतिर्गोप्ता कलिकालपरात्परः। मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाता च तत्त्वज्ञः तत्त्वं तत्त्वप्रकाशकः। शुद्धो बुद्ध्यो नित्यमुक्तो युक्ताकारो जयप्रदः प्रलयो मितमायश्च मायातीतो विमत्सरः। मायानिर्जितरक्षश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लोको मायानिर्वञ्चकः सुखः। सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः शरवः कलिपावनः। रसोरसज्ञः सम्मानो तपश्चक्षु च भैरवः घ्राणो गन्धस्पर्शनं च। स्पर्शोऽहङ्कारमानदः। नेति नेतीतगम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासा कविरङ्गिराः। भृगुर्वसिष्ठश्च वनो तुम्बुरार्नरतो मलः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रश्च विश्वपः। याजको याजमान्यश्च पावकः पितरस्तथा श्रद्धा बुद्धिक्षमा तन्द्र मन्त्रो मन्त्रयुतस्वरः। मन्त्रो मन्त्रयुतस्वरः। मन्त्रो मन्त्रयुतस्वरः। राजेन्द्रो भूपति कण्ठमाली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकामधुगुत्तमः। गणपतीशपो भ्राता पिता माता च मारुती सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात्। कामजित् कामदहनः कामकाम्यफलप्रदः मुद्राहारी रक्षोघ्नः क्षितिभारहरो बलः। नखदंष्ट्रायुधो विष्णुभक्तो भयवरप्रदः दर्पः दर्पदो दृप्तः शतमूर्तिः अमूर्तिमान्। महानिधिर्महाभागो महाभोगो महाददः महाकारो महायोगी महातेजा महोद्युतिः। महाकर्मा महानादो महामन्त्रो महामतिः महाशयो महोदारो महादेवात्मको विभुः। रुद्रकर्मा क्रूरकर्मा रत्ननाभकृतागमः अम्बोधिलङ्घनसिंहो नित्यो धर्मप्रमोदनः। जितामित्रो जयः सामो विजयो वायुवाहनः जीवदाता सहस्रांशुः मुकुन्दो भूरिदक्षिणः। सिद्धार्थ सिद्धिद सिद्धिसङ्कल्पसिद्धुहेतुका सप्तपातालभरणः सप्तर्षिगणवन्दितः। सप्ताधिलङ्घनो वीरः सप्तद्वीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः। सप्तलोकैकमकुटः सप्तहोता स्वराश्रयः सप्तच्छन्दो निधिः सप्तच्छन्दः सप्तजनाश्रयः। सप्तसामोपगीतश्च सप्तपातालसंश्रयः मेधावी कीर्तिदः शोकहारी दौर्भाग्यनाशनः। सर्ववश्यकरो भर्गो दोषघ्नः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखघ्नो बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः। नरनारायणस्तुत्यो नरनादो महेश्वरः। मेखली कविची ब्राजिष्णुर्शुषुसारदिः। मेखली कविची खड्गी ब्राजिष्णुर्विष्णुसारदिः। बहुयोजन विस्तीर्ण पुच्छ पुच्छ हतासुरः। दुष्टग्रह निहन्ता च पिशाचग्रहघातुकः। बालग्रह विनाशी च धर्मो नेता कृपाकरः। उग्रकृत्योग्रवेगश्च उग्रनेत्रः शतक्रतुः। शतमन्युः स्तुतः स्तुति स्तुति स्तोत्रमहाबलः। समग्रगुणशाली च व्यग्रो रक्षो विनाशकः। रक्षोघ्नहस्तो ब्रह्मेशः श्रीधरो भक्तवत्सलः। मेघनादो मेघरूपो मेघवृष्टिनिवारकः। मेघजीवनहेतुश्च मेघश्यामपरात्मकः। समीरतनयो बोद्धा तत्त्वविद्याविशारदः। अमोघो मोघवृद्धिश्च इष्टदो निष्ठानिशकः। अर्धो अर्धापहारी च समर्थो रामसेवकः। अर्धीधनःसुरारातिः पुण्डरीकाक्षात्मभूः। संकर्षणो विशुद्धात्मा विद्याराशिसुरेश्वरः। अचलोद्धारको नित्यः सेतुकृदामसारथिः। आनन्दः परमानन्दो मृत्यः कूर्मो निधिः समः। अचलोद्धारको नित्यः सेतुकृद्रामसारथिः। आनन्दः परमानन्दो मत्स्यः कूर्मो निधिः समः। वराहो नारसिंहश्च वामनो जमदग्निजः। रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरः। नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः। कर्माध्यक्षः सुराध्यक्षो विश्रमो जगतां पतिः। जगन्नाथ कपिश्रेष्ठ सर्ववास सदाश्रयः। सुग्रीवादिस्तुतः शान्तः सर्वकर्मप्लवङ्गमः। नखदारतरक्षश्च नखायुधविशारदः। कुशलः सुधनशेषो वासुकिस्तक्षकः सर्वः। कुशलः सुधनशेषो वासुकिस्तक्षकस्वरः। स्वर्णवर्णो बलाढ्यश्च रामपूज्यो गणाशनः। कैवल्यदीपः कैवल्यो गरुडपन्नो गोगुरुः। किल्यारावहतारातिगर्वः पर्वतवेदना। वज्राङ्गो वज्रवेगश्च भक्तो वज्रनिवारकः। नखायुधो मणिग्रीवो ज्वालामाली च भास्करः। प्रौढप्रातपस्तपनो भक्ततापनिवारकः। शरणं जीवनं भोक्ता नानाचेष्टो ह्यचञ्चलः। सुस्तस्तोष्टास्यहो दुःखस्य मनपवनात्मजः। पावनः पावनः कान्तो भक्तो गस्सहनो बलः। मेघनादरिपुरुषेह नादसंहृतराक्षसा। मेघनादरिपुर्मेघ नादसंहृतराक्षसः। क्षरोक्षरो विनीतात्मा वानरेशाः सताङ्गतिः। श्रीकण्ठशितिकण्ठश्च सहाय सहनायकः। अस्तूलस्त्वनर्मोर्गो देवः संस्कृतिनाशनः। आध्यात्मविद्यासारश्च अध्यात्मकुशलसुधीः। अस्तूलस्त्वनुर्गो देवः संस्कृतिनाशनः। अध्यात्मविद्यासारश्च अध्यात्मकुशलसुधीः। अकलश्म सच्चहेतु सच्चग सच्चगोचरः। सच्चगर्भ सच्चरूपः सच्च सच्च पराक्रमः। अञ्जना प्राणलिङ्गश्च वायुवंशोद्भवः सुधी। भद्ररूपो रुद्ररूपः शूरपश्चित्ररूपधृत्। मैनकावन्दितः सूक्ष्मदर्शनो विजयो जयः। क्रान्तदिग्मण्डलो रुद्रः प्रकटीकृतविक्रमः। कम्भुकण्ठप्रसन्नात्मा ह्रस्वनाशो वृकोधरः। लम्बोष्ठः कुण्डली चित्रमाली योगविदाम्बरः। विपश्चित्कविरानन्दविग्रहोऽन्यनशासनः। फल्गुनी नूनरव्योग्रो योगात्मा योगतत्परः। फल्गुनी सूनुरुव्यग्रो योगात्मा योगतत्परः। योगवेद्यो योगरक्तो योगयोनिर्दिगम्बरः। अकारादिक्षकारान्त वर्णनिर्मितविग्रहः। उलूखलमुखः सिंहसंस्तुतः परमेश्वरः। श्लिष्टजङ्गः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः। उलूखलमुखः सिंहसंस्तुतः परमेश्वरः। श्लिष्टजङ्गः श्लिष्टजानुः श्लिष्टपाणिः शिखाधरः। सुशर्मामितशर्मा च नारायणपरायणः। जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णुः स्थाणुरेव च। हरिरुद्रानुकृद्वक्षस्कम्पनो भूमिकम्पनः। हरिरुद्रानुकृद्वक्षकम्पनो भूमिकम्पनः। गुणप्रवाहसूत्रात्मा वीतरागः श्रुतिप्रियः। नागकन्या भयध्वंसी रुक्मवर्णकपालभृत्। अनाकुलो भवोपायो नपायो वेदपारगः। अक्षरपुरुषो लोकनाथ रक्ष प्रभुदृढः। अष्टाङ्गयोगफलभुक् सत्यसन्धः पुरुष्टुतः। श्मशानस्थाननिलयः प्रेतविद्रावणक्षमः। पञ्चाक्षरपरः पञ्चमातृको रञ्जनध्वजः। योगिनी वृन्दवन्द्यश्च शत्रुघ्नोऽनन्तविक्रमः। ब्रह्मचारीन्द्रियैर्बृत दण्डो दशात्मकः। ब्रह्मचारीन्द्रियरिपुर्धृत दण्डो दशात्मकः। अप्रपञ्चः सदाचार शूरसेन विदारकः। वृद्धप्रमोदश्चानन्द सप्तजिह्वापतिधरः। नवद्वारपुराधारः प्रत्यगः सामगायकः। षट्चक्रधाम स्वर्लोको भयकृन्मानदो मदः। सर्ववश्यकरः शक्तिर्नेचातनन्तमङ्गलः। अष्टमूर्तिधरो नेता विरूपस्वरसुन्दरः। धूमकेतुर्महाकेतुर्सत्यकेतुर्महारथः। नन्दिप्रियः स्वतन्त्रश्च मेखली समरप्रियः। लोहाङ्गः सर्वविद्धन्वी षट्कलः सर्व ईश्वरः। फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः। धर्माध्यक्षो धर्मपलो धर्मो धर्मप्रदोर्धरदः। पञ्चविंशतितत्त्वज्ञा स्तारकः ब्रह्मतत्परः। त्रिमार्गवसतिर्भीम सर्वदुःखनिबर्हणः। ऊर्जस्वा निर्गलः शूली माली गर्भो निशाचरः। रक्ताम्बरधरो रक्तो रक्तमाला विभूषणः। वनमाली शुभाङ्गश्च श्वेतश्वेताम्बरो युवा। जयो जयो परिवारः सहस्रवदनकविः। शाकिनी ढाकिनी यक्षरक्षो भूतौघभञ्जनः। सज्जो जातः कामगतिज्ञानमुक्तिर्यशस्करः। शम्भुतेजाः सार्वभौमो विष्णुभक्तप्लवङ्गमः। चतुर्नवतिमन्त्रज्ञं पौलस्य फलदर्पः। सर्वलक्ष्मीप्रदः श्रीमानानन्दप्रियईरितः। सर्वलक्ष्मीप्रदः श्रीमानङ्गदप्रियईरितः। स्मृतिर्बीजं सुरेशानां संसारभयनाशनः। उत्तमश्रीपरिवागः श्रीगुरुर्गा च कामधृक्। सदा गतिर्मातरिश्वा रामपादाब्जषट्परः। नीलप्रियो नीलवर्णो नीलवर्णप्रियसुहृत्। रामदूतो लोकबन्धुरन्तरात्मा मनोरमा। श्रीरामध्यानकुद्वीर सदा किं पुरुषस्तुतः। रामकार्यान्तरङ्गश्च शुद्धिर्गतिरामनामयः। रामकार्यन्तर्गतश्च शुद्धिर्गतिरनामयः। पुण्यश्लोकः परानन्दः परेशः प्रियसारथिः। लोकस्वामी मुक्तिदाता सर्वकारणकारणः। महाबलो महावीरः पारावारागतिर्गुरुः। समस्तलोकसाक्षी च समस्तसुरवन्दितः। सीता समेत श्रीरामपादसेवा दुरन्धरः। समस्तलोकसाक्षी च समस्तसुरवन्दितः। सीता समेत श्रीरामपादसेवा दुरन्धरः। इति श्री आञ्जनेय सहस्रनामस्तोत्रं सम्पूर्णम्।